श्रीश्रुतय ऊचुः। जय जय जहि अजामजितदोषगृभीतगुणान् त्वम् असि यद्दात्मना समवरुद्धसमस्तभगः। अगजगदोकसाम् अखिलशक्त्यवबोधकते क्वचिद् अजयात्मना च चरतोऽनुचरेन्निगमः। बृहद् उपलब्धम् एतद् अवयन्त्य अवशेषतया यत उदयास्तमयौ विकृतेर्मृदिवा विकृतात्। अत ऋषयो दधुस्त्वयि मनोवचनाचरितं कथम् अयथा भवन्ति भुवि दत्तपदानि नृणाम्। इति तव सूरयस्त्र्यधिपतेऽखिललोकमलक्षपणकथामृताब्धिम् अवगाह्य तपांसि जहुः। किम् उत पुनः स्वधामविधुताशयकालगुणाः परमभजन्ति ये पदम् अजस्रसुखानुभवम्। धृतय इव श्वसन्त्य असुभृतो यदि तेऽनु विधा महदहमादयो उण्डम् असृजन् यदनुग्रहतः। पुरुषविधोऽन्वयोऽत्र चरमोन्नमयादिषु यः सदसतः परं त्वम् अथ यद्येष्ववशेषं मृतम्। उदरम् उपासते य ऋषिवर्त्मसु कूर्पदृशः परिसरपद्धतिं हृदयम् आरुणयोदहरम्। तत उदगाद् अनन्त तव धाम शिरः परमं पुनर्इह यत्समेत्य न पतन्ति कृतान्तमुखे। स्वकृतविचित्रयोनिषु विशन् इव हेतुतया तरतमतश्च कास् अनलवत् स्वकृतानुकृतिः। अथ वितथा स्वमूष् अवितथान् तव धाम समं विरजधियो उनुयन्त्य अभिविपण्यव एकरसम्। स्वकृतपुरेष् अमीष्व अबहिरन्तरसंवरणं तव पुरुषं वदन्त्य अखिलशक्तिधृतो ओंशकृतम्। इति नृगतिं विविच्य कवयो निगमावपनं भवत उपासतेऽङ्घ्रिम् अभवं भुवि विश्वसिताः। दुरवगमात्मतत्त्वनिगमाय तवात्ततनोश्चरितमहामृताब्धिपरिवर्तपरिश्रमणाः। न परिलषन्ति केचिद् अपवर्गम् अपीश्वरते चरणसरोजहं सकुलसङ्गविसृष्टगृहाः। त्वदनुपथं कुलायम् इदम् आत्मसुहृत्प्रियवच्चरति तथोन्मुखे त्वयि हिते प्रिय आत्मनि च। न बत रमन्त्य अहो असदुपासनयात्महनो यदनुषया भ्रमन्त्य उरुभये कुशरीरभृतः। निभृतमरुन्मनोक्षदृढयोगयुजो हृदि यन्मुनय उपासते तद् अरयोऽपि ययुस्मरणात्। त्रिय उरगेन्द्रभोगभुजदण्डविषक्तधियो वयम् अपि ते समाः समदृशोऽङ्घ्रिसरोजसुधाः। कैहनुवेद बतावरजन्मलयो उग्रसरं यत उदगाद्रशिर्यम् अनुदेवगणा उभये। तर्हि न सन्न चासद् उभयन्न च कालजवः किम् अपि न तत्र शास्त्रम् अवकृष्य शयीत यदा। जनिम् असतः सतो मृतिम् उतात्मनि ये च भिदां विपणं मृतं स्मरन्त्य उपदिशन्ति त आरुपितैः। त्रिगुणमयः पुमान् इति भिदा यद् अबोधकृता त्वयि न ततः परत्र स भवेद् अवबोधरसे। सद्दिवमनस्त्रिवृत्त्वयि विभात्य असद् आमनुजात् सद् अभिमृशन्त्यशेषम् इदम् आत्मतयात्मविदः। न हि विकृतिं त्यजन्ति कनकस्य तदात्मतया स्वकृतम् अनुप्रविष्टम् इदम् आत्मतया वसितम्। तव परिये चरन्त्य अखिलसत्त्वनिकेततया त उत पदाक्रमन्त्य अविगणय्य शिरो निरृतेः। परिवयसे पशून् इव गिरा विबुधान् अपि तांस्त्वयि कृसौहृदाः खलु पुनन्ति न ये विमुखाः। त्वम् अकरणस्वराड् अखिलकारकशक्तिधरस्तव बलिम् उद्वहन्ति समदन्त्य अजयानिमिषाः। वर्षभुजो अखिलक्षितिपतेरिव विश्वसृजो विदधति यत्र येत् अधिकृता भवतश्चकिताः। स्थिरचरजातयस्युरजयोत्थनिमित्तयुजो विहर उदीक्षया यदि परस्य विमुक्तततः। न हि परमस्य कश्चिद् अपरो न परश्च भवेद्वियत इवापदस्य तव शून्यतुलां दधतः। अपरिमिता ध्रुवास्तनुभृतो यदि सर्वगतास्तर्हि न शास्यतेति नियमो ध्रुवनेतरथा। अजनि च यन्मयं तद् अविमुच्य नियन्तृ भवेत् समम् अनुजानतां यद् अमतं मतदुष्टतया। न घटत उद्भवः प्रकृतिपूरुषयोरजयोरुभययुजा भवन्त्य असुभृतो जलबुद्बुदवत्। त्वयि त इमे ततो विविधनामगुणैः परमे सरित इवार्णवे मधुनि लिल्युरशेषरसाः। नृषु तव मयया भ्रमम् अमीष्ववगत्य भृशं त्वयि सुधियो भवे दधति भावम् अनुप्रभवम्। कथम् अनुवर्ततां भवभयं तव यद्भ्रुकुटिः सृजति मुहुस्त्रिनेमिरभवच्छरणेषु भयम्। विजितहृषीकवायुभिरदान्तमनस्तुरगम्य इह यतन्ति यन्तुम् अतिलोलम् उपायखिदः। व्यसनशतान्विताः समवहाय गुरोश्चरणं वणिज इवाजसन्त्य अकृतकर्णधरा जलधौ। स्वजनसुतात्मदारधनधामधरासुरथैस्त्वयि सति किन्नृणां श्रयत आत्मनि सर्वरसे। इति सद् अजानतां मिथुनतो रतये चरतां सुखयति कोऽन्व इह स्वविहते स्वनिरस्तभगे। भुवि पुरुपुण्यतीर्थसदनान्नृषयो विमदास्त उत भवत्पदाम्बुजहृदोऽघभिदङ्घ्रिजलाः। दधति सकृन्मनस्त्वयि य आत्मनि नित्यसुखेन पुनरुपासते पुरुषसारहरावसथान्। सत इदम् उत्थितं सद् इति चेन्ननु तर्कहतं व्यभिचरति क्व च क्व च मृषा न तथो भययुक्। व्यवहृतये विकल्प इषितोऽन्धपरम्परया भ्रमयति भारतीत उरुवृत्तिभिरुक्थजडान्। न यद्दिदम् अग्र आसन भविष्यद् अतो निधनाद् अनुमितम् अन्तरा त्वयि विभाति मृषैकरसे। अत उपमीयते द्रविणजातिविकल्पपथैर्वितथमनोविलासमृतमित्य अवयन्त्य अबुधाः। स यद् अजयात् अजाम् अनुशयीतगुणांश्चजुषन् भजति सरूपतां तद् अनुमृत्युम् अपेत भगः। त्वम् उत जहासि तां हिरिव त्वचम् आत्तभगो महसि महीयसेष्टगुणिते परिमेय भगः। यदि न समुद्धरन्ति यतयो हृदि कामजटा दुरधिगमो सतां हृदि गतो स्मृतकण्ठमणिः। असुतृपयोगिनाम् उभयतोऽप्य असुखं भगवन्ननपगतान्तकाद् अनधिरूढपदाद् भवतः। त्वद् अवगमीन वेत्ति भवदुत्थशुभाशुभयोर्गुणविगुणान्वयांस्तर्हि देहभृतां च गिरः। अनुयुगम् अन्वहं सगुणगीतपरम्परया श्रवणभृतो यतस्त्वम् अपवर्गगतिर्मनुजैः। द्युपतय एव तेन ययुरन्तम् अनन्ततया त्वम् अपि यदन्तराण्डनिचयाननुसावरणाः। ख इव रजांसि वान्ति वयसा सह यच्छ्रुतयस्त्वयि हि फलन्त्य अतन्निरसनेन भवन्निधनाः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे।